गुरुभ्यो नमः। पातञ्जलयोगसूत्राणि अथ प्रथमः पादः। समाधि नाम प्रथमः पादः। अथ योग अनुशासनम् योगश्चित्तवृत्तिनिरोधः। तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र। वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः। प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः। प्रत्यक्ष अनुमान आगमाः प्रमाणानि। विपर्ययः मिथ्या ज्ञानम् अतद्रूपप्रतिष्ठम्। शब्दज्ञान अनुपाती वस्तुशून्यः विकल्पः। अभाव प्रत्यय आलम्बना वृत्तिः निद्रा। अनुभूत विषय असंप्रमोषः स्मृतिः। अभ्यास वैराग्याभ्यां तन्निरोधः। तत्र स्थितौ यत्नः अभ्यासः। सः तु दीर्घकाल नैरन्तर्य सत्कार आसेवितः दृढभूमिः। दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम्। तत्परं पुरुषख्यातेः गुणवैतृष्ण्यम्। वितर्क विचार आनन्द अस्मिता रूप अनुगमात् सम्प्रज्ञातः। विराम प्रत्यय अभ्यास पूर्वः संस्कारशेषः अन्यः। भव प्रत्ययः विदेह प्रकृतिलयानां। श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषां। तीव्र संवेगानाम् आसन्नः। मृदु मध्य अधिमात्रत्वात् ततः अपि विशेषः। ईश्वर प्रणिधानात् वा क्लेशकर्म विपाक आशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः। तत्र निरतिशयं सर्वज्ञबीजम्। सः पूर्वेषामपि गुरुः कालेन अनवच्छेदात्। तस्य वाचकः प्रणवः। तत् जपः तदर्थभावनम्। ततः प्रत्यक्चेतना अधिगमः अपि अन्तरायाः अभावः च। व्याधिस्त्यान संशय प्रमाद आलस्य अविरति भ्रान्तिदर्शन अलब्धभूमिकत्व अनवस्थितत्वानि चित्तविक्षेपाः ते अन्तरायाः। दुःख दौर्मनस्य अंगमे जयत्व श्वास प्रश्वासाः विक्षेपसः भुवः। तत्प्रतिषेधार्थम् एकतत्व अभ्यासः। मैत्री करुणा मुदित उपेक्षानां सुख दुःख पुण्य अपुण्य विषयानां भावनातः चित्त प्रसादनम्। प्रच्छर्दन विधारणाभ्यां वा प्राणस्य। विषयवती वा प्रवृत्तिः उत्पन्ना मनसः स्थितिनिबन्धनी। विशोका वा ज्योतिष्मती। वीतराग विषयं वा चित्तम्। स्वप्ननिद्रा ज्ञान आलम्बनं वा। यथा अभिमत ध्यानात् वा परमाणु परममहत् वा अन्तः अस्य वशीकारः। क्षीणवृत्तेः अभिजातस्य एव मणेः ग्रहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः। तत्र शब्द अर्थ ज्ञान विकल्पैः संकीर्णा सवितर्का समापत्तिः। स्मृति परिशुद्धौ स्वरूप शून्यम् एव
अर्थमात्र निर्भासा निर्वितर्का एतया एव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं च अलिङ्गपर्यवसानं ता एव सबीजसमाधिः निर्विचारवैशारद्यैः अध्यात्मप्रसादः ऋतंभरा तत्र प्रज्ञा श्रुत अनुमान प्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात् तच्च संस्कारः अन्यसंस्कारप्रतिबन्धी तस्य अपि निरोधे सर्वनिरोधात् निर्बीजः समाधिः इति पातञ्जलयोगदर्शने समाधिनिर्देशो नाम प्रथमः पादः। ॐ शान्ति शान्ति शान्तिः। गुरुभ्यो नमः। हरिः ओम। धन्यवाद।